मैडम आरम्भं कुर्मः वा? आं स्वामी। इदानीं तत्र एकाम्बरेश्वर वर्णने अन्तिमः श्लोकः कृष्णानुर्वदति किं सुखस्तुतौ हंसमयूरवाहन प्रगोतो गरुडासनोऽसौ क्षीराब्धि तीरा वसतोऽपि वासं करोत्यसो गृध्रसरोन्तिकेऽस्मिन् अननुरूपमयं विजयराघवः वर्तते इति वर्णते। किं यः विजयराघवः सुखेन सुखस्तुतौ शुक्राचार्य गुरुणा स्तुतिकृतः हंसः मयूरः उतु उभावपि वाहनभूतं तत्र हंसवाहनः कः ब्रह्मा मयूरवाहनः कः षडाननः तादृशमुखे षडाननमुखो तैः इन्द्रियादि देवैः प्रगीतः नाम प्रकर्षेण वर्णितः न केवलं तद् असौ गरुडासनः गरुडवाहनः अयं न क्षीराब्धितीरा वसतः क्षीरसागरे तीरे वसति चेदपि असौ अस्मिन् गृध्रसरस्तीरे अन्तिके वासं करोति एतत् समीचीनं नास्ति खलु इति नाम शुक्राचार्येण प्रशंसितः ब्रह्मा षडाननादि वाहन तत्र देवताभिः वर्णितः गरुडोपरि स्थितः विजयराघव भगवान् क्षीरसागरतीरे स्थितेऽपि गृध्रसरस्तीरे किमर्थम् आगतः अतः अननुरूपं वर्तते अयम् इति वर्णयति विश्वावसुः तदेतत् दयापयोनिधेरस्य भूषणमेव दयासमुद्रस्य दयासागरस्य भूषणमेव दूषणं नास्ति इति विश्वावसुः खण्डयति तत्तादृगुत्तमपदे तमसः परस्तात् कामैर अतुलसीभिरचिर्चितोऽपि अत्र आविरस्ति हरिरेषचिरं नराणां दृष्टिं कृतार्थयितुम् एव दृढानुकम्पः स्वामिन् अयं परमात्मा श्रीमन्नारायणः कीदृशः इत्युक्ते तमसः परमो दाता इति तमसः अज्ञानस्यापि परसः परस्तात् परस्मिन् वर्तते अतः तत्तादृगुत्तमपदे तथाविध उत्तम वैकुण्ठे अयं अस्तामयैः इत्युक्ते दोषरहितः अतुलसूरिभिः अर्चितः सदा पश्यन्ति सूरयः इति अनन्त गरुड विश्वक्सेनादिभिः सनक सनन्दन सनत्सुजातादिभिः अर्चितः अपि अत्र आविरस्ति अत्र आविरभूत् अत्र अवतारं कृतवान् कुतः इत्युक्ते एषः हरिः इत्युक्ते एषः हरिः विजयराघवरूपः आविरासीत् कुतः चिरं प्रकटितो वर्तते कुतः नराणां नेत्रं सफलयितुं मनुष्याणां दर्शन आनन्दजननाय अयम् आविर्भूतः अतः न कोऽपि दोषः विजयराघवस्वामिनः उपरि वर्तते इति एतावत् पर्यन्तं कविना एकाम्बरेश्वर वर्णनम् इति शीर्षकानुगुणं काञ्चीनगर वर्णनं कृतम् अवगतं वा स्वामी? हलो अवगतम्। इदानीं दक्षिणतः विमानं दक्षिणभागे
वसावयति तथा क्षीरनदी क्षीरनदी नाम पालाறு इति उच्यते अस्माभिः तत्र गंगा सिंधु सरस्वती भवहरा तुंगा पतंगात्मजा गंगाभ्यास तरंगिणी वदगदत् यंगार भंगावगा सुग्धा सुग्धारासमणि मनीषि जनतारब्धावगा मुगुः मुग्धा नामपि शुद्ध बुद्धि जननी दुग्धापका दृश्यते आपगाः इत्युक्ते नदी इत्यर्थः दुग्धापका इत्युक्ते क्षीरनदी दृश्यते दृश्यमानो वर्तते कीदृश क्षीरनदी इति वर्ण्यते अत्र किं किं गंगा सिंधु सरस्वती गंगा सिंधु नदी गंगा गंगा सिंधु नदी सिंधु नाम अन्या नदी वर्तते गंगा सिंधुः इति एकं पदम् अथवा गंगा इति एकं पदं सिंधु इति एकं पदम् एवं सरस्वती भवहरा तुंगा भवः नाम संसारः संसारतापनाशिनी तुंगभद्रा नदी गंगा सिंधु नदी सरस्वती नदी तुंगभद्रा पतंगात्मजा पतंगात्मजा नाम सूर्यस्य आत्मजा सूर्यात्मजा इत्युक्ते यमुना नदी कालिंदी सूर्यतनया यमुना भार्गवी सदा इति अतः तद् पश्यन्तु गंगा नदी सिंधु नदी सरस्वती नदी तुंगभद्रा नदी यमुना नदी रंगाभ्यास नदी इत्युक्ते रंगनाथ क्षेत्रं यद् वर्तते श्रीरंग क्षेत्रं तत्रे तरंगयुक्ता कावेरी नदी तरंगिणीव तगयति अंगार भंगावः अंगारं नाम पापानाम् अंगाराः पापानाम् अंगारः इत्युक्ते दाहकः तासां तावत् भंगावः नाश संपादिनी किमस्ति शुचां सुग्धारा समणि शुचां धारायाः समणि नाम दुःखानां या पंक्तिर्वर्तते तस्याः पंक्तेः विनाशयति मनीषि जनतारब्धावगा मनीषि जनता मनीषिर्नाम मनीषिणः इत्युक्ते विद्वांसः विदुषां समूहेन उपक्रांत अवगाहनादि स्नानादिकं कृता तादृश मुग्धानां मुग्धः इत्युक्ते मूर्खाः अपि मुग्ध शब्दस्य सुन्दरः इति एकर्थः मूढः इति एकर्थः अतः शुद्ध बुद्धि जननी निर्मल बुद्धिं या जनयति सा दुग्धापगा दृश्यते इदानीम् अत्र प्रश्नाः एतेषां तत्र प्रभावः वर्णितः एतासां नदीनां प्रभावः वर्णितः एतासां नदीनां परन्तु तस्याः अपि नद्याः अथवा तासां नदीनामपि श्रेष्ठता अस्याः क्षीरनद्या वर्तते इति वर्णयति कविः कुतः इत्युक्ते अयम् अरसाणिपाळ इति ग्रामः क्षीरनदी तीरे एव वर्तते काञ्जीपुर क्षेत्र समीपे बाहुनदी क्षीरनदी तीरे एव वर्तते इति प्रथास्ति गंगा सिंधु सरस्वती भवहरा तुंगा पतंगात्मजा रंगाभ्यास तरंगिणी वदगयत्यंगार भंगावगा दुग्धाधार समय मनीषि जनतारब्धावगा मुग्धा नामपि शुद्ध बुद्धि जननी दुग्धापगा दृश्यते एक विज्ञप्ति स्वः अस्माकम् आचार्याणां जन्म नक्षत्रमस्ति अस्माकम् आचार्य इत्युक्ते अस्माकं वेदान्त अध्यापनं यैः कृतं पुदुकोटे स्वामिनः इति तेषां जन्म नक्षत्रमस्ति ते एव अमुं ग्रन्थं दासाय पाठितवन्तः अतः इदानीं तेषां स्मरणं करोमि इदानीं पश्यतु द्वितीयः श्लोकः मम दुग्ध नदी धनदीकृत मज्जन
मानवा नवाम्बोभिः बुद्धजातनुता तनुतां तनुतां तनुतापहृत् धनगाधनताम्। पश्यन्तु, नव नवाम्बोभिः, नवम नाम नूतनम, अम्बुः नाम जलम, नवानि अंबांसि धनीकृताः तेन नूतन जलराशिभिः विद्यमानः नवाम्बोधिः धनीकृत मज्जन्मानवाः। धनीकृत मज्जन्मानवाः इत्युक्ते एतावत् पूर्वं ये दरिद्राः आसन् ते तावत् यदा अस्यां क्षीरनद्याम् अवगाहनं कृतवन्तः इदानीं ते कुबेरसदृशाः धनाढ्याः जाताः। अवगतं वा? आम स्वामी। बुधजातनुता, बुधानां पंडितानां समूहेन स्तुता या नदी सा किं करोति? तनुतां तनुतां, तनोः, तनुः इत्युक्ते तनु विस्तारे शरीरम् इत्यर्थः। शरीरं तनोः तापकृत् संतापहर्त्री दुग्ध नदी वर्तते। नाम मम संबंधात्, मम नदी संबंधात् शरीरस्य संतापं नाशयति इयं तत्र क्षीरनदी इति। तनुतां क्षीणत्वं तनुतां करोतु अपकृत् धनाघणानां, नाम पापानि विनाशयति अयम्। अतः एतादृशरूपेण क्षीरनदी वर्तते इति वर्णयति। इदानीं कृषाणोः किञ्चित् कोपः आगतः। भवतु एवम्, अथापि क्षीरतरङ्गिन्या विधिना कृता विसरता एवं भवतु, परन्तु क्षीरनद्याः विधिना रसरहिता अनात्साध्यता अस्ति। भवन्तः जानन्ति वा, काञ्जीपुरे विद्यमान क्षीरनदी क्षीरनदी जलं तावत् सम्यक् प्रायः पेयं न भवति, कलुष्ययुक्तं भवति इति वर्णयति अयं। कथं? कालुष्यलेश विदुरा मधुरा पिबयो नदी रोचते साधवो युक्ता नो चेल्लवण सिन्धुना। पश्यतु, कालुष्य लेश विदुर, कालुष्यं नाम मालिन्यं, लेशः किञ्चित् अपि नास्ति चेदपि मधुरा अपि पयो नदी, मधुरा अतीव मधुरा चेदपि लवणसिन्धुना युक्तो चेत्, लवणसिन्धुना नाम लवणम् इत्युक्ते वयं जानीमः क्षारसागर युक्तं सज्जनाय रोचते। नाम लवण संतृप्तं यद् क्षीरपानं तद् धर्मशास्त्रं निषिद्धं वर्तते। तद्वत् क्षीरनदी जलं तावत् यद्यपि मधुरा तथापि लवणपूरितं लवणभरितं वर्तते, तद् धर्मशास्त्रविरुद्धं वर्तते इति वर्णयति। अवगतं वा? अवगतं स्वामी, अवगतं। इदानीं विश्वावसु गुणमपि पणसि दोषतया, पुनः पुनः भवान् गुणं दोषत्वेनैव वर्णयति। पश्यतु, क्वचन समागत सिन्धुनि धुनि जले साधुनि स्नानं भङ्गविलोपं कलयति सङ्गडयति श्रियमिति स्मरन्ति बुधाः। बहुनां क्रियापदानां प्रयोगः कृतः अत्र। किं? समागतः सिन्धुः, सिन्धुः नाम समुद्रे इत्यर्थः। सिंधु समुद्र संगतः, अतः समागत सिंधुनि किं करोति? साधुनि, साधुनि नाम पवित्रतया क्वचित् धुनीजले, धुनीजलं नाम नदीजलं, नदीजलं स्नानं किं करोति? पङ्कविलोपं कलयति। पङ्कम् इति शब्दस्य पापः इति एकः अर्थः, तादृश पापस्य विलोपं नाशयति। एवं श्रियं सम्पादयति, उत्पादयति। एवं बुधाः स्मरन्ति, पंडिताः स्मरन्ति। किं समुद्रे
सम्बद्धोऽपि समुद्रसम्बद्धोऽपि पवित्रभूतायाः अस्याः नद्याः जलं तावत् स्नानकरणेन पापं नाशयति सम्पत्तिं ददाति एवं पंडिताः वदन्ति एवमेव पंडितानां प्रभावः वर्तते इदानीं बाहानदी इति बाहानदी नाम चैयारु इति उच्यते द्राविडभाषायां चैयारु इति सैयारु इति तदेव काञ्ची समीपे वर्तते तदपि तत्र रसाल्लिपाळि समीपे एव वर्तते तत्र इदानीं क्षीरनदी तावत् किञ्चित् दूरे वर्तते परन्तु रसानिपाळि समीपे एव बाहानदी वर्तते पुनः कञ्चित् दक्षिणेदं दाय मोहादिदोषरहितां तटवासि देहि व्यूहाय कामपि मतिं महतीं दिशन्ति स्वागा करोति दुरितानि शुभप्रवाह भागानदी बुधसमूहकृतावगाः स्वामिन् अयं श्लोकः किं करोति किं वदेति इत्युक्ते मोगादिदोषरहितां तटवासि देहि अस्मिन् तीरे यो वासं कुर्वन्ति तेषां सर्वेषां देहिनां प्राणिनां व्यूहः समूहः एतावत् बाहानदी तीरे वसन्ति तेषां प्राणिनां सर्वेषां समूहानां मोगादिदोषरहितां मोह लोभ मोह मद मात्सर्यादि दोषरहितां किं करोति आदि लोभादि रहितां कामपि अनिर्वाच्यां कामपि यत्कमपि अनिर्वाच्यां महतीं मतिं दिशन्ति स्वर्गापवर्गरूप महाफलं ज्ञानं च ददति इत्यर्थः अवगतं वा एतावत् बाहानदी तीरे वसन्ति तेषां तावत् बुधजन समूहं ये वर्तन्ते तेषां तावत् ज्ञानं ददाति बाहानदी तीरवासिनां कृते इयं नदी स्वागा करोति पश्यन्तु बदसमूहकृतावगाः पंडितानां समूहैः स्नानं यत्र कृतं तद् शुभावगा शुभप्रवाह मंगलकरयुक्ता किं करोति दुरितानि पापानि स्वाहा करोति विनाशयति पश्यन्तु अत्र विद्यमानविषयः कः इत्युक्ते एतावत् बाहानदी तीरे वसन्ति तेषां बुद्धिं ददाति मोहादिदोषरहितां बुद्धिं ददाति एतावत् अत्र पंडिताः अपि स्नानं कृतवन्तः तेषामपि पापं नाशयति एतादृश पापनाशिनी इयं बाहानदी वर्तते इति वर्णयति इदानीं पश्यतु इदानीं स्वग्रामं वर्णयति अस्याश्च उत्तरे तीरे श्रोत्रियोत्तम निवासयोग्यः श्रोत्रियाणामग्निहोत्रादिनिष्ठानां निवासयोग्यः समग्र गुणोऽसौ आग्राहः संलक्ष्यते अत्र संपूर्ण गुणैः कुश समित्यादि समृद्धियुक्त अग्रहारः कश्चन वर्तते इति स्वग्रामं वर्णयति अत्र अनेन वयं समापयामः अस्तु मैडम मैडम धन्योस्मि स्वामी इतोपि श्लोकद्वयम् अस्ति तद् समापयामि इति वदामि इतोपि किञ्चित् कर्णानन्दकरत्पुरन्मधुकर व्याघार बाघापगा रोदस्सागिमरन्दतुन्दिलभयः कल्याणकुल्यावृतः आत्रेयान्वयविद्वदद्वरगविर्गन्धानुबन्धार्पितक्षेमो भात्यरसानि पालयिधिः ग्रामोऽभिरामो भुवि स्वग्रामं वर्णयति स्वामी अयम् कर्णानन्दकरः श्रोत्रयोः सर्वदा आनन्दजनकः किं
स्फुरन् मधुकर स्फुरन्ति प्रकाशन्ते किं मधुकर व्याहार मधुकरः मधुकराणां व्याहारः इत्युक्ते मधुकराणां शब्दध्वनिः गुञ्जारवः इत्युच्यते तत्र तादृशरूपेण बाघापगारोधः बाघापगाः बागुनदी तटे सागिमरन्दतुन्दिलभयः तत्र वृक्षाः तटे विद्यमान शाकिनः नाम वृक्षाः तेषां मरन्दैः तुन्दिलस्य परिपूर्णपयस्य तुन्दिलं नाम परिपूर्णयुक्तस्य पय कल्याणकुल्यावृतः जलस्य कल्याणि कुल्याभिः कुल्यां नाम तत्र माडु इत्युच्यते एरि इति महाराष्ट्रभाषायां कालवा इति पृच्छ्यते आत्रेयान्वय अत्र अयम् आत्रेयवंशजातीयः विदुषाम् आत्रेयान्वद विद्वदध्वररघर विदुषाम् अध्वरेषु यज्ञेषु पुरोडास वपादीनाम् अनुबन्धेन अर्पितम् आत्रेयान्वय विद्वदध्वरगविर् गन्धानुबन्धार्पित किं क्षेमो भात्यरसाणि पालयति तादृश कुशलं क्षेममस्त्रियाम् इति क्षेमं मङ्गलकरम् इति अभिरामः अतीव मनोहरः भूमि अरसाणि पाले नाम ग्रामः भासते कविः स्वग्रामम् अत्र वर्णयति अवगतं वा कवेः स्वग्रामवर्णनम् अत्र कृतम् அந்த அரசாணி பாளைங்கிறது அவ்வளவு பிரசித்தமா இருக்கு ஆத்திரேய கோலத்திரத்துல பிறந்ததான அந்த வித்வான்களாலே யாகம் பண்ணப்படக்கூடியதான அந்த வாசனையோட கூடினதான ரொம்ப அழகா இருக்கக்கூடியதான அரசாணிப்பாளையங்கிற கிராமமானது இருக்கு அயம் கிராமः तावत् केन अग्रहारम् इत्युक्ते तद् राज्ञा तत्र प्रथा वर्तते तद्वत् अयमपि ग्रामः कश्चन राज्ञा विद्याचरणं सन्तुष्टम् इति कारणात् दत्तम् इति चारित्रिकस्थितिः इतोपि श्लोकद्वयं समापयामि मैडम् अस्तु स्वामी इतोपि श्लोकद्वयमे नगरस्यम् अग्रहारो वहत्येत रघुनाथाभिरक्षितः स्वादु अग्रे साधुषु मध्ये श्रेष्ठाः अत्रे गोत्र संपूर्णाः गोत्राणां सरयूपेतः यूपः तेषां यूपस्तम्भः नाम यज्ञ पशुबन्धनार्थं स्तम्भः वर्तते तत् किं वर्तते साकेतनगराश्चितं साकेतनगरम् इति अत्र पश्यन्तु इदं क्षेत्रं कथं वर्तते इत्युक्ते साकेतनगरमिव वर्तते अयोध्यानगरमिव वर्तते अग्रहारो वहत्येषः अयम् अग्रे सरव्या नद्याः उपेतः रघुनाथाभिरक्षितः रघुनाथदीक्षितः इति कवेः पितुः नाम तत्र एवं साकेतक्षेत्रं नगरं तावत् रघुनाथदीक्षितेन रामचन्द्रेण अभिरक्षितः एषः अग्रहारः अयोध्यायाः शोभां वहति अयोध्या सदृश शोभायुक्तमिदं वर्तते इति वर्णयति स्वग्रामं स्वग्रामम् अयोध्या सादृश्यं वर्णयति कविः सर्वः सगन्धेषु विश्वसिति इति माघः कथयति तद्वदत्र किञ्चित् विमानम् उन्नमय्य नद्योपाद्वद्यम् अवलोक्य चारुगुणैः सन्मणिभिर्जुष्टा बाहानदीपयस्विन्योः उपकूलमग्रहारः उदग्रहारा इवावनिर्बान्ति पश्यन्तु अत्र श्रीरङ्गक्षेत्रम् अत्र स्मर्तव्यम् श्रीरङ्गक्षेत्रे यदा एकत्र कावेरी नदी अन्यत्र तावत् उत्तर कावेरी इति कोल्लिडम् इति उच्यते
उभयोर्नद्योर्मध्ये यथा श्रीरङ्गक्षेत्रे भगवान् रङ्गनाथः विराजते तद्वत् अयमपि ग्रामः वर्तते इति वर्णयति। किं चारुगुणैः चारवः गुणाः दया दाक्षिण्यादि गुणाः सन्मणिभिर्जुष्टा पश्यन्तु चारुगुणैः सन्मणिभिः सतां साधूनां श्रेष्ठानां मणिभिः रत्नैः जुष्टा वर्तते का वागानदी पयस्विन्योः वागानदी पयक्षीरनद्योः उपकूलमग्रहारः कूलस्य समीपे उपकूलम् इति अवीभावसमापः समीपार्थे उपयेतव्यम् उपकूलमग्रहाराः उदग्रहाराः इव वावने भान्ति अयमग्रहारः भूमेगे उन्नतहारः इव वर्तते। अवगतं वा? यद्यपि भारतदेशे बहूनाम् अग्रहाणानां विद्यमाने सति अयमग्रहारः विशेषः किम् इत्युक्ते उभयनदी समीपे वर्तते तीरे वर्तते इति कारणात् अयम् अतीव उन्नतः इति वर्णयति। अन्तिमः श्लोकः उभयनदी किं किं स्वामी? उभयनदी किं किं? बाहु नदी अनन्तरम् अत्र वाघानदी क्षीरनदी पालारु अमुं ग्रामान् कदङ्गारमग्रहारान् प्रदक्षते सुवृत्तमुत्तारहिता यदेनानाशिता जनाः नदीद्वय तीरस्थान् ग्रामान् अग्रहारं प्रदक्षते इति वदन्ति। अस्माकं ग्रामः अपि अग्रहारः एव नीडामङ्गलम् इति ग्रामः अपि अग्रहारः। कुतः इत्युक्ते एकत्र वेण्णारु इति नदी अपरत्र भामिनी आदि उभयोर्मध्ये ग्रामः वर्तते अस्माकं ग्रामः। अनेन नूतनतया कश्चन अंशः ज्ञातः यत्र नदीद्वयोर्मध्ये एकः ग्रामः वर्तते तत्र ब्राह्मणाः वासं कुर्वन्ति चेत् स अग्रहारः इति नाम्ना प्रचक्षते इति। अन्यदपि एकम् अस्ति अग्रहारशब्दस्य अन्योपि अर्थः वर्तते। एकत्र शिवमन्दिरम् अपरत्र विष्णोः मन्दिरमपि एकस्मिन्नेव स्थाने भवति चेत् तदपि अग्रहार इति नाम्ना व्यवह्रियते। अमून् ग्रामान् कदङ्गारम् अग्रहारान् प्रचक्षते सुवृत्तमुक्ता रहिता यदेनेनाशिता जनाः। अत्र सुन्दर वर्तुलाकृतिभिः सहिताः वर्तन्ते। एवं रूपेण अद्य वयं बाहानदी अनन्तरं क्षीरनदी उभयोः नद्योः वर्णनारूपेण अस्य ग्रन्थस्य कर्तुः ग्रामविषये वयं ज्ञातवन्तः। अस्माकं साफल्यमपि जातम् इति अहं धन्यतां मन्यामहे वयं। मैडम धन्यवाद स्वामी।